समस्त जननीं वंदे चैतन्यस्तन्यदायिनीं श्रेयसीं श्रीनिवासस्य करुणामिव रूपिणीम्। अत्र अस्मिन् दिने अस्य वर्गस्य अन्तिमे दिने वयं तावत् शाब्दबोध विषये विशिष्टम् एकम् अंशं पश्यामः। यद्यपि श्वः अपि अस्माकं वर्गस्य समापनसत्रं भवति, मम पाठनं तु न भविष्यति। सर्वे इमां सूचनां स्वीकुर्वन्तु। श्वः अपि अस्माकं वर्गस्य कार्यं वर्तते, परन्तु मम पाठनं न भवति। आदर्शवाक्यार्थः भविष्यति, अनन्तरं विशिष्टातिथीनां भाषणं भविष्यति। अतः भवन्तः सर्वेपि श्वः अपि आगच्छन्तु इति सूचना मया दीयते। अस्मिन् दिने शाब्दबोधो नाम वाक्यार्थबोधः किल। वाक्यार्थबोधस्य आकारः कः इति विचारः क्रियते। तत्र रामः ग्रामं गच्छति इति प्रसिद्धं वाक्यं स्वीकरोतु। तत्र सर्वेपि अवगच्छन्ति रामः ग्रामं गच्छति इत्युक्तौ तत्र रामः इति कश्चन सः ग्रामं प्रति गच्छति, गमनक्रिया रामस्य भवति इति सर्वे जानाति, सर्वे जानन्ति। परन्तु यः शाब्दबोधः भवति तस्मिन् शाब्दबोधे मुख्यविशेष्यः कः। मुख्यविशेष्यो नाम पदार्थाः परस्परम् अन्वीयन्ते किल। पदार्थाः परस्परं यदा अन्वयं प्राप्नुवन्ति एकं विशेषणं तस्य अन्यत् विशेष्यं, तस्य विशेष्यस्यापि अन्यत् विशेष्यं, एवं रूपेण पदार्थाः भविष्यन्ति। तत्र अन्तिमः विशेष्यः मुख्यविशेष्यः इति उच्यते। सः मुख्यविशेष्यः कः इति महान् विचारः वर्तते दार्शनिकानां मध्ये। तत्र वैयाकरणाः वदन्ति धात्वर्थः मुख्यविशेष्यः इति वदन्ति। भाट्टमीमांसकाः वदन्ति आख्यातं नाम तिङ्, तस्य अर्थः भावना। भावना एव शाब्दबोधे मुख्यविशेष्यतया भासते इति वदन्ति। नैयायिकाः एवं वदन्ति प्रथमान्तार्थः, प्रथमा विभक्तेः प्रकृतिः, तत्र वर्तमानं यत् प्रातिपदिकं तस्य अर्थः एव मुख्यविशेष्यः इति वदन्ति। मया एकत्र उदाहरणे समन्वयः क्रियते। रामः ग्रामं गच्छति। ग्रामकर्मक गमन अनुकूल कृतिमान् एकत्व विशिष्टः रामः इति बोधः नैयायिकमते भवति। ग्राम कर्मक गमन अनुकूल कृतिः प्रयत्नः, तादृश प्रयत्नाश्रयः
एको रामः एकत्वविशिष्टः रामः इति बोधः नैयायिकमते भवति। तदानीं किं भवति? रामः मुख्यविशेष्यः भवति। अन्ते सः किल भवति, रामः मुख्यविशेष्यः भवति। तत्र मीमांसकाः एवं वदन्ति, आख्यातस्य अर्थः भावना। भावना मुख्यविशेष्यभूता इति ते वदन्ति। तर्हि तेषां मते कथं बोधः? रामः ग्रामं गच्छति इत्यत्र रामकर्तृका अथवा रामनिष्ठा, रामकर्तृका इत्यपि तेषां मते वक्तुं शक्यते। रामकर्तृका, ग्रामकर्मिका भावना इति तेषां मते तत्र शब्दबोध आकारः। भावना मुख्य विशेष्यतया भाति। वैयाकरणमते कथं भवति इति चेत्, वैयाकरणमते रामः ग्रामं गच्छति इत्यत्र रामकर्तृकं गमनम् इति बोधः। अत्र गमनं धात्वर्थः, धात्वर्थः मुख्यविशेष्यतया भासते। एवं तु सामान्यतः भवद्भिः अत्र परिचयः प्राप्तः। वैयाकरणमते कथं, मीमांसकमते कथं, नैयायिकमते कथं इति। मीमांसकमतं किञ्चित् प्रथमतः वदामः। मया प्रथमतः एव उक्तमस्ति, रामः ग्रामं गच्छति इत्यत्र गमनभावना रामकर्तृका इति बोधः तैः स्वीक्रियते। आख्यातस्य अर्थः भावना। ति इति वर्तमाननिर्देशः वर्तते, वर्तमानकालोऽपि अर्थः। तत्र गच्छति, गच्छतः, गच्छन्ति इति वदामः चेत् तत्र गच्छति इत्यत्र एकवचनं वर्तते। एकवचनस्य संख्या अर्थः। एवञ्च ति इत्यत्र संख्यापि अर्थः, वर्तमानकालोऽपि अर्थः, कृतिः अपि अर्थः। तत्र वर्तमानकालः, संख्या च, वर्तमानकालः संख्या च कृतौ अन्वेति। वर्तमानकालः कृति संख्या च कृतौ अन्वेति। भावप्रधानम् आख्यातम् इति निरुक्तम्। भावो नाम भावना। भावना प्रधानं नाम विशेष्यभूता भवति। कुत्र? आख्यातार्थाः ये भवन्ति, भावना, कालः, अनन्तरं संख्या, एतेषां त्रयाणां मध्ये इतरयोः द्वयोः कृते भावना विशेष्या भवति इति तस्य निरुक्तस्य अर्थः। एते तावत् मीमांसकाः भावप्रधानम् आख्यातम् इत्यत्र भावशब्दस्य
धात्वर्थः इति वैयाकरण परिभाषां न स्वीकुर्वन्ति। धात्वर्थः केवल शुद्धः भाव इत्यभिधीयते इति वैयाकरण परिभाषा। तां परिभाषां वैयाकरणा एव त्यक्तवन्तः तस्य भावः स्वतलौ इत्यत्र, तस्य भावः त्वतलौ इत्यत्र इति तेषाम् अभिप्रायः। परन्तु भावे इति सूत्रमस्ति, पाणिनिसूत्रं, तत्र घञ् प्रत्ययः विहितः वर्तते। तत्र भावशब्दस्य धात्वर्थः अर्थः इति तु अन्यदेतत्। एते वदन्ति नैयायिकमतं प्रातिपदिकार्थः प्रथमान्तार्थः मुख्यविशेष्यः इति यत् अस्ति तत् अयुक्तम्। कुतः? चैत्रः इति एतावन्मात्रम् उक्तं, शाब्दबोधः न भवति। चैत्रः अस्ति इत्युक्तौ शाब्दबोधः भवति। तेन क्रियापदम् अपेक्षितम्, आख्यातार्थः अपेक्षितः, एवञ्च आख्यातार्थः मुख्यविशेष्यः भवति इति एतेषां निर्णयः। तत्र नैयायिकः वदति, भोः सर्वत्र आख्यातं प्रयोक्तव्यमिति न नियमः, पण्डितश्चैत्रः इति प्रयुज्यते, तत्र अस्ति इति शब्दः नास्ति, तथापि शाब्दबोधः भवति। तत्र आख्यातार्थः मुख्यविशेष्यः इति भवता कथं वक्तुं शक्यते? आख्यातमेव न प्रयुक्तं किल इति चेत् तत्र मीमांसकाः वदन्ति अस्तिर्भवन्ति परः प्रथमपुरुषे अप्रयुज्यमानोऽप्यस्ति, प्रथमपुरुषः अप्रयुज्यमानोऽप्यस्ति इति निरुक्तम्। कात्यायनस्मरणं, कात्यायनवाक्यमिदं। तत्र अस्तिः असुधातुः भवन्ति परः, भवन्ति इति लटः प्राचां संज्ञा, नाम लडन्तः असुधातुः तत्र प्रयुज्यते, अप्रयुज्यमानोऽप्यस्ति इति। अतः पण्डितश्चैत्रः इति प्रयुज्यते चेदपि तत्र अस्तीति न प्रयुक्तं चेदपि अस्तीति अस्माभिः अध्याहर्तव्यम् इति एतेषाम् आशयः। अस्तु, इतः परं तत्र उच्यते मीमांसकैः सर्वत्र आख्यातार्थः भावना मुख्यविशेष्यभूता, तस्यां भावनायाम् इतरे सर्वेपि पदार्थाः अन्वीयन्ते इति तेषाम् अभिप्रायः। तत्र ते वदन्ति, पश्यन्तु रामः ग्रामं गच्छति इति प्रयोगः, एकत्वं रामे अन्वयति, गमनं भावनायाम् अन्वयति, ग्रामपदार्थः ग्रामम् इति द्वितीयार्थे कर्मत्वे अन्वयति। एवं तत्र तत्र अन्वयकथनापेक्षया प्रातिपदिकार्थं विना अन्यः सर्वोऽपि अर्थः भावनायाम् अन्वयति इति कथनमेव युक्तं, लघुभूतं। प्रातिपदिकार्थः तु सुबर्थे अन्वयति, ग्रामम् इत्यत्र ग्राम इति प्रातिपदिकार्थः सुबर्थे कर्मत्वे अन्वयति। सुबर्थः एकत्वं वा द्वित्वं वा प्रातिपदिकार्थे अन्वयति, तद्भिन्नं सर्वमपि भावनायामेव अन्वयति इति एकः कार्यकारणभावः अस्माभिः कल्प्यते। भवतां मते तस्य तस्य पदार्थस्य तत्र तत्र अन्वयः उक्तः इति गौरवम् इति वदति। मया पूर्वमे उक्तम्, एतेषां मते रामः इत्यत्र प्रथमायाः कर्तृत्वमर्थः वररुचिमतानुसारेण अथवा प्रातिपदिकार्थः अर्थः इति उक्तमस्ति। तत्र वैयाकरणैस्तु किमुक्तं,
प्रातिपदिकार्थलिंग परिमाणवचनमात्रे प्रथमा इत्यत्र तावत् पाणिनिमतानुसारेण प्रातिपदिकार्थः अर्थः इत्युक्तम्। वररुचि मतानुसारेण तत्र कर्तृत्वम् अर्थः इत्युक्तम्। अभिहितकारकवाचिनी प्रथमा इति उक्तवान्। तत्र मीमांसकमते एकं प्रमाणमस्ति। किं प्रमाणं? तद्भूतानां क्रियार्थेन समाम्नायः इति जैमिनिः आचार्यः वदति। तद्भूतानां तेषु विद्यमानानाम् इत्यर्थः। क्रियार्थेन समाम्नायः, क्रियार्थत्वेन समाम्नायः। क्रिया नाम भावना। भावनायाम् अन्वयार्थमेव पदार्थेषु विद्यमानानां शब्दानां समाम्नायः भवति। अन्यत्रापि उक्तमस्ति आचार्येण जैमिनिना आम्नायस्य क्रियार्थत्वादिति। तत्रापि क्रियाशब्दस्य अंशत्रय विशिष्ट भावना इत्यर्थः। अंशत्रय विशिष्ट भावना इति अर्थः स्वीक्रियते। परन्तु एते सर्वेपि विषयाः विवरीयन्ते चेत् समयः न भवति। तत्र किं भावयेत्, केन भावयेत्, कथं भावयेत् इति आकाङ्क्षात्रयपूर्त्यर्थं साध्यं साधनम् इति कर्तव्यता। इति कर्तव्यता नाम कर्तव्यप्रकारः। एतद्विशिष्टा भावना तत्र शास्त्रेण उच्यते इति भगवान् जैमिनिः। अतः भावना मुख्य विशेष्य भूता इत्यत्र जैमिनेर आचार्यस्य अभिमतिः वर्तते। तथा गौतमस्य कोऽपि निर्णयः नास्ति इति एते वदन्ति। अनन्तरं मीमांसकाः नैयायिकं प्रति पृच्छन्ति। ओदनं पचति इति प्रयोगः अस्ति। तत्र प्रथमान्त प्रयोग एव नास्ति। तत्र प्रथमान्तार्थः कथं शाब्दबोधे मुख्य विशेष्यः इति वक्तुं शक्यते? न मया तत्र रामः इति अध्याह्रियते इति वक्तुं न शक्यते। अध्याहारं विनापि शाब्दबोधः अनुभवसिद्धः सर्वेषां वर्तते। अयम् एको दोषः। द्वितीयो दोषः चैत्रेण सुप्यते इति भावे प्रयोगः। चैत्रेण सुप्यते। तत्र अकर्मक धातवः ये भवन्ति तेषां धातूनां कर्मणि प्रयोगः नास्ति किल? तदानीं किं भवति? भावे प्रयोगः इति नाम। तत्र अकर्मक धातवः के इति चेत् वृद्धि क्षय भय जीवित मरणं लज्जा सत्ता स्थिति जागरणं शयन क्रीडा रुचि दीप्त्यर्थं धातुगणं तम अकर्मकम् आहुः इति कश्चन प्राचीन श्लोकः भवतु। तत्र अकर्मक धातवः स्वपिति, रामः स्वपिति। तत्र रामेण सुप्यते इति भावे प्रयोगः भवति। अत्र अयं भावे प्रयोगः। भावे प्रयोग विषये अत्र उच्यते। तत्र प्रथमान्तार्थः मुख्य विशेष्यः न भवितुमर्हति। चैत्रेण ओदनः पच्यते इति उच्यते। तत्र ओदनः इति प्रथमान्त प्रयोगः अस्ति। चैत्रेण सुप्यते इत्यत्र प्रथमान्त प्रयोगः नास्ति। प्रथमान्तार्थः मुख्य विशेष्यः इति कथं वक्तुं शक्यते इति ते पृच्छन्ति।
एवञ्च तेषां मते तत्र तत्र प्रयोगाणां शाब्दबोधवर्णनमपि वर्तते। तत् महान् समयः भवति, अस्माभिः त्यज्यते। सामान्यतः रामः ग्रामं गच्छति इत्यत्र शाब्दबोधः मया उक्तः वर्तते। ते तावत् कर्मणि प्रयोगस्थलेपि पच्यते इत्यत्र भावना एव मुख्यविशेष्या इति वदन्ति। तत्र नैयायिकादयः भावना नाम कृतिः किल, कृतिः कस्यापि पदस्य अर्थः न इति वदन्ति। अयम् एकः विषयः। शाब्दबोधे मूर्धन्याः वैयाकरणाः एवं वदन्ति, वाक्यं नाम किम्? सुप्तिगन्तचयो वाक्यम् इति आह कोशकारः। तत्र सुबन्तं नाम नाम, सुबन्तं नाम नाम, तिङन्तं नाम क्रियापदम्, नाम नमति आख्यातार्थं प्रति विशेषणी भवति इति निरुक्तभाष्ये उक्तं। नमति आख्यातार्थं प्रति विशेषणी भवति इत्यर्थः। वाक्ये वाक्ये हि इदं तु भाष्ये नास्ति, इदं भाष्ये अस्ति। वाक्ये हि आख्यातं प्रधानं तदर्थत्वात् गुणभूतं नाम। तत्र नमति आख्यातं प्रति विशेषणी भवति इति निरुक्तभाष्ये अस्ति वा इति अहं न जानामि, इदं प्रसिद्धं, परन्तु इदं निरुक्तभाष्ये अस्ति। वाक्ये हि आख्यातं प्रधानं तदर्थत्वात् गुणभूतं नाम इति। पश्यतु, तेन किं भवति? आख्यातार्थं प्रति नामार्थः गुणः विशेषणं, तर्हि नामार्थः मुख्यविशेष्यः भवितुं नार्हति, विशेषणमेव भवितुम् अर्हति। तत्र भावप्रधानम् आख्यातम् इति निरुक्तं। तेन भावस्य धात्वर्थस्य विशेष्यत्वं भवति। किं निरुक्तं वाक्यं? चत्वारि पदजातानि नाम आख्यात उपसर्ग निपाताः इति उक्त्वा उक्तमस्ति निरुक्ते सत्वप्रधानानि नामानि इति नामलक्षणं, भावप्रधानम् आख्यातम् इति च तत्र उक्तमस्ति। पश्यन्तु किम् अत्र विवक्षितम् इति चेत् सत्वं नाम नामार्थः, सत्वं नाम लिंगसंख्यान्वययोग्यम् इति व्याख्यातम्। लिंगं संख्या च यत्र अन्वेतुं योग्यं, यत्र अन्वेति तत् सत्वं भवति। उदाहरणं वदामि वा? तत्र रामे लिंगं संख्या च अन्वेति, धात्वर्थे लिंगं संख्या च अन्वेति वा? भावनायां लिंगं संख्या च अन्वेति वा? अतः लिंगसंख्यान्वययोग्यं सत्वम् इति उच्यते। रामः ग्रामं ओदनम् इत्यादिषु सत्वं प्रधानं विशेष्यम् इत्यर्थः। नाम तत्र संख्यां प्रति सत्वं प्रधानम्। आख्यातं नाम वैयाकरणमते तिङन्तं, केवल तिङ् आख्यातम् इति भाट्टमते उक्तं, मीमांसकमते उक्तं। एतैस्ति किम् उच्यते? तिङन्तम् आख्यातम् इति उच्यते। पश्यतु, सर्वम् आख्यातजं नाम इत्यत्र सर्वम् आख्यातजं नाम इत्यत्र आख्यातपदेन आख्यात एकदेशः धातुः उच्यते। आख्यातम् आख्यातेन क्रिया सातत्ये इति वार्तिकम्। तत्र आख्यातपदं तिङन्ते प्रयुज्यते इति।
तिवाद्यन्तम् आख्यातम् इति न्यायसूत्र विवरणे उक्तमस्ति। न्यायसूत्र विवरणे वार्तिककारेण उक्तमस्ति इति। एवञ्च भावो नाम धात्वर्थः, धात्वर्थः तावत् प्रधानभूतः वर्तते। नामार्थं प्रत्यपि धात्वर्थः प्रधानभूतः वर्तते। नामार्थं प्रत्यपि धात्वर्थः प्रधानभूतः वर्तते इत्यादिकं तत्र वर्तते। एवञ्च तेषां मते तिङन्तस्थले भावप्रधानम् आख्यातम् इति निर्वचनबलेन धात्वर्थः प्रधानभूतः। स च धात्वर्थः नामार्थं प्रत्यपि प्रधानभूतः वर्तते। नाम इत्युक्तौ नमति धात्वर्थं प्रति विशेषणी भवति इति किल व्याख्यानं कृतम्। अस्तु, अत्र धात्वर्थः मुख्यविशेषः इति भवता उच्यते। नैयायिकास्तु प्रथमान्तार्थः मुख्यविशेषः इति वदन्ति। तत्र काचन अनुपत्तिर्वर्तते वा इति पृच्छति। तत्र अनुपत्तिः उच्यते, प्रसिद्धा अनुपत्तिः। भगवान् भाष्यकारः पश्य मृगो धावति इत्यत्र धात्वर्थस्यैव मुख्यविशेष्यत्वं प्रतिपादयति। सः वदति तत्र पश्य मृगो धावति इत्यत्र एकवाक्यत्वं भाष्यकारस्य इष्टम्। अस्माभिः एवम् उच्यते, मृगकर्तृक धावनं पश्य इति उच्यते। मृगकर्तृक धावनं धावति मृगः इत्यत्र अर्थः। मृगकर्तृक धावनं पश्य इति अर्थवर्णनम् अस्माभिः क्रियते। नैयायिकमते कथं कर्तव्यं? धावति मृगः, धावनाश्रयः मृगः, तं मृगं पश्य इति तैः वक्तव्यं। तदानीं मुख्यविशेष्यद्वयं जातं। धावति मृगः इत्यत्र मृगः मृगः मुख्यविशेष्यः। अनन्तरं पश्य त्वम् इत्युक्तौ युष्मदर्थः मुख्यविशेष्यः। एवञ्च मुख्यविशेष्यद्वयं भवति चेत् वाक्यभेदः भवति। भगवता भाष्यकारेण तु तत्र एकवाक्यता उक्ता महाभाष्ये। अनन्तरं पचति भवति इति प्रयोगः वर्तते। पाकक्रिया भवति इत्यर्थे। इदं तु नैयायिकमते वक्तुं न शक्यते। इदं भाष्यं वर्तते प्रसिद्धं, क्रियापि कृत्रिमं कर्म, क्रियापि हि क्रियया ईप्सिता भवति, कया क्रियया? संदर्शनादि क्रियया इति वर्तते भाष्ये। एवञ्च एतादृश भाष्यस्य उपपादनं कर्तव्यं चेत् प्रथमान्त अर्थ मुख्यविशेष्यक बोधः न स्वीकर्तव्यः। भवतां मते कथं बोधः उच्यते इति चेत् अस्माकं मते तु तत्र क्लेशः नास्ति। कथम् इति चेत्
मृगकर्तृक धावनम मृगकर्तृक धावन कर्मकम दर्शनम इति बोधः अस्माकं मते भविष्यति। मृगकर्तृक धावन कर्मकं दर्शनम इति बोधः अस्माकं मते भविष्यति। अत्र महान् विचारः वर्तते, कथं तत्र शाब्दबोधः वक्तव्यः इति अग्रे समयात् चेत् अहं वदामि। अत्र कथं बोधः वक्तव्यः इति संक्षेपेण वदामि। चैत्रः तण्डुलं पचति इत्यत्र आश्रये तु तिङ्स्मृताः इति उक्तं किल तैः। सुपः अपि कर्म अर्थः तेषां मते, कर्मणि द्वितीया इत्यस्ति। तण्डुल अभिन्नः आश्रयः, तादृश आश्रयक विक्लुप्तिः पचति इत्यत्र पाको नाम विक्लुप्ति अनुकूल व्यापारः। विक्लिप्ति अनुकूल व्यापारः, विक्लिप्तिः नाम विक्लेदनम् इति उच्यते किल, कश्चन परिणामः। अयं परिणामः तण्डुले वर्तते। तण्डुल आश्रयिक विक्लिप्तिः, तदनुकूलः चैत्र अभिन्न आश्रयकः वर्तमानः व्यापारः इति बोधः। तिङः अपि आश्रयः अर्थः। चैत्र अभिन्नः यः आश्रयः, चैत्राभिन्न आश्रयकः वर्तमानः व्यापारः इति बोधः प्राचीनमते। नवीनमते तु मया तस्मिन् दिने उक्तमस्ति, कर्मत्व शक्तिमान् द्वितीयायाः अर्थः। आश्रये तु तिङ्स्मृताः, आश्रयः अर्थः इति प्राचीनमतम्। तथा च नवीनमते तु एवं उच्यते, चैत्रः पचति इत्यत्र चैत्र अभिन्न कर्तृकः वर्तमानः पाकः इति अर्थः। चैत्र अभिन्न आश्रयकः इति प्राचीने उक्तम्, अत्र चैत्र अभिन्न कर्तृकः इति एतैः उच्यते। नैयायिकमतं पश्यामः। नैयायिकास्तावत् प्रथमान्तार्थः मुख्यविशेष्यः इति वदन्ति। ते वदन्ति आख्यातं सर्वत्र प्रयुज्यते इति निर्बन्धः नास्ति। शशी दिवस धूसरः विगत यौवना कामिनी सरो विगत वारिजं मुखम अनक्षरं स्वाकृतेः प्रभुर्धन परायणः सतत दुर्गतः सज्जनः नृपांगण गतः खलः मनसि सप्त शल्यानि मे इति प्रयुङ्क्ते सः कविः। तत्र कुत्रापि आख्यातपदं दृश्यते वा इति। तत्र वैयाकरणाः मीमांसकाश्च वदन्ति, अस्तिर्भवन्ती परः प्रथमपुरुषः अप्रयुज्यमानोऽप्यस्ति इति कात्यायनवचनमस्ति। अतः तत्र क्रियापदम् अस्ति इति स्मर्तव्यम् इति योजनीयम् इति। तत्र उच्यते त्वं पंडितः इति प्रयुक्तम्, अहं पंडितः इति प्रयुक्तं। तत्र अस्ति इति अध्याहर्तुं न शक्यते। तत् कात्यायन वचन बलात् अस्ति इत्येव अध्याहर्तुं शक्यम्। असि इति वा अस्मि इति वा अध्याहर्तुं तु न शक्यते। तत्र उच्यते तथा नास्ति। अस्तिर्भवन्ति परः इति
वचनमस्ति किल तद् वचनं कथम् आगतं सामान्यतः यत्र क्रियापदं नास्ति तत्र क्रियापदं तावत् अस्ति इति मन्तव्यम् इति तत्र क्रियापदम् अध्याहर्तव्यम् इति विधिर्नास्ति पश्यतु कल्की म्लेच्छान्तकः इति प्रयुज्यते तत्र भविष्यति इति किल अध्याहर्तव्यम् रामो रावणस्य हन्ता इत्यस्ति तत्र अभवदि आसीत् इति किल अध्याहर्तव्यम् एवञ्च अस्तिर्भवन्ति परः इति वाक्यं सम्भवदभिप्रायेण यत्र सम्भवति तत्र भवतु अन्यथा मास्तु न केवलं तत् त्रयः कालाः इति प्रयुज्यते तत्र किं पदम् अध्याक्रियते त्रयः कालाः सन्ति इत्युच्यते वा त्रयः कालाः अभवन् इत्युच्यते वा त्रयः कालाः भविष्यन्ति इत्युच्यते वा त्रिधापि वक्तुं न शक्यते तदेव उक्तमस्ति वैयाकरणैः प्रायशः वाक्यस्य सुत्तिङन्त समुदायत्वात् सुबन्तानाञ्च प्रायः क्रियाविशेषणत्वात् धातोश्च क्रियावाचकेन पुरस्फूर्तिकत्वात् इच्छावशाद्वा प्रथमतो धात्वर्थनिरूपणं बोध्यम् इति वैयाकरणभूषणकाराः वदन्ति प्रथमतः धात्वर्थवादः किमर्थं स्थापितः इति पृष्टे प्रायशो वाक्यस्य सुबन्त सुत्तिङन्त समुदायत्वात् इत्युक्तवन्तः अत एव प्रायशः इत्युक्तम् एवञ्च तिङन्तरहितमपि वाक्यम् अस्ति इत्यर्थः न केवलं तत् सुत्तिङन्तचयो वाक्यम् इत्यत्र विवरणं किमस्ति ज्ञायते वा सुबन्तचयः तिङन्तचयः सुत्तिङन्तचयः इति प्रयोगः कृतः तर्हि सुबन्तचयत्वं नाम केवलं सुबन्तः एव अस्ति इत्यर्थः इदमपि मञ्जूषायां वर्तते आचार्येण उक्तमेव वर्तते अनन्तरं अस्तिर्भवन्ति परः इति वाक्यम् अस्माकं बाधकं नास्ति इति उक्तं नैयायिकैः अनन्तरं नैयायिकाः वदन्ति पश्यन्तु प्रथमान्तार्थः मुख्यविशेष्यः प्रायशः भवति तस्माकं मतम् ओदनं पचति इत्यत्र प्रथमा विभक्तिर्नास्ति किल इति चेत् व्युत्पत्तिवादे गदाधर भट्टाचार्येणैव द्वितीयायाम् उक्तम् आख्यातार्थविशेष्यकस्यापि बोधस्य सम्भवात् इति चतुर्थ्याम् उक्तं व्युत्पत्तिवादे एषोऽर्घ्य शिवाय नमः इत्यत्र निपातार्थस्यापि मुख्यविशेष्यत्व सम्भवात् इति च नैयायिकानां मते कोऽपि निर्बन्धः नास्ति प्रथमान्तार्थः एव मुख्यविशेष्यः इति नियमः नास्ति सति सम्भवे प्रथमान्तार्थः मुख्यविशेष्यः भवति इति आचार्याणाम् अभिप्रायः तत्र पदवाक्यरत्नाकरः इति कश्चन ग्रन्थः तत्र एवम् उक्तमस्ति कश्चन पुरुषः प्रयाति तस्य पादयोः अभिवादय इति वदति तस्य इत्यनेन पुरुषः परामृश्यते वा भावना परामृश्यते वा धात्वर्थः परामृश्यते वा पुरुषः एव परामृश्यते प्रयाति पुरुषस्तस्य पादयोः अभिवादय इत्यादौ प्रथमान्तार्थः प्राधान्यात् मृश्यते मृश्यते नाम परामृश्यते तदा तदा नाम तच्छब्देन सामान्यतः तथा एवं मया अयं विषयः ह्यः उक्तः व्याकरणम् अधीते यः वैयाकरणः इति अस्ति तत्र वैयाकरणमते व्याकरणम् अधीते यः इत्यत्र यत्कर्तृकव्याकरणाध्ययनम् इति विग्रहवाक्यात् बोधः वृत्तिवाक्यात्
व्याकरणाध्ययनकर्ता इति बोधः। तत्र समानप्रकारकत्वं नास्ति भवतां मते। समानविशेषणविशेष्य भावः विवरणवाक्यस्य विव्रियमाणवाक्यस्य च नास्ति। अस्माकं मते तु तत्र व्याकरणम् अधीतेयः इत्यत्रापि अन्यत्रापि वैयाकरणः इति वृत्तिवाक्ये वृत्ति पदेपि एकाकारः बोधः लभ्यते। न्यायकुसुमाञ्जलि ग्रन्थः प्रसिद्धः ग्रन्थः। आचार्य उदयनाचार्याणां तत्र आस्तिक अग्रेसरः ते तैः उक्तमस्ति अतएव अनुभवोऽपि यावदुक्तं भवति तावदुक्तं भवति अतएव अनुभवोऽपि यावदुक्तं भवति पाकानुकूलवर्तमानयत्रवान् तावदुक्तं भवति पचतीति। पचतीत्यत्र पाकानुकूल यत्नवान् इति बोधः एव इष्टः अनुभवसिद्धः इति आचार्याः वदन्ति। अतः पचति रामः इत्यत्र पाकानुकूल प्रयत्नवान् रामः कृतिमान् रामः इति नैयायिकबोधः उचितः इति नैयायिकाः प्रतिपादयन्ति। तत्र प्रश्नः वर्तते भावप्रधानम् आख्यातम् इति निरुक्तं नैयायिकमतस्य कथम् अनुकूलं भवति इति। तत्र नैयायिकाः वदन्ति इदम् अनुकूलमेव वर्तते। भावशब्दस्य भावना अर्थ इति मीमांसकाः, धात्वर्थः क्रिया अर्थः इति वैयाकरणाः। एवञ्च क्रियायाः मुख्य विशेष्यत्वं भवति, भावनायाः विशेष्यत्वं भवति इति ते पृच्छन्ति। अत्र नैयायिकाः वदन्ति भावप्रधानम् इत्यत्र भावशब्दस्य भावना अर्थः मीमांसकमतवत्, परन्तु इयं भावना धात्वर्थं प्रति विशेष्यभूता इत्येव आचार्यः निरुक्तकारः वदति। न तु तिङर्थानां मध्ये भावना विशेष्या इति वा। तत्र तिङर्थं प्रति धात्वर्थः विशेष्यः इति वा निरुक्तकारः वदति। किं वदति? धात्वर्थं प्रति तिङर्थः विशेष्यं भवति, तिङर्थः विशेष्यः भवति। तिङर्थेषु मध्ये कः विशेष्यः? भावनैव इति तत्र निगमयति सूत्र निरुक्तकारः। पदवाक्यरत्नाकरे प्रसिद्ध श्लोकः वर्तते भावप्रधानमाख्यातम् इति निर्वचन स्मृतेः आख्यातार्थेषु भावस्य प्राधान्यम् अनुशिष्यते इति प्रसिद्धं तत्र वाक्यं पदवाक्यरत्नाकरे वर्तते। एवञ्च तिङर्थाः त्रयः कालः संख्या भावना च, तेषु मध्ये धात्वर्थं प्रति भावना एव भावनैव मुख्य विशेष्या इति एते वदन्ति। अत्र प्रश्नः चैत्रेण सुप्यते इत्यत्र प्रथमान्तार्थः मुख्य विशेष्या कथं भवितुमर्हति? प्रथमान्तपदमेव नास्ति किल इति चेत् इष्टम्। अस्माभिः किम् उक्तं? सति संभवे, सति संभवे प्रथमान्तार्थः मुख्य विशेष्यः इति अस्माभिरुक्तं। यत्र संभवः नास्ति तत्र तु अन्यः मुख्य विशेष्यः भवितुम् अर्हति। इतः परम्
मीमांसकैः कश्चन प्रश्नः कृतः वर्तते नैयायिकानाम् उपरि। सर्वेपि पदार्थाः प्रातिपदिकार्थ भिन्नाः, सुबर्थ लिंग भिन्नाः, लिंग संख्या भिन्नाः, भावनायामेव अन्वीयन्ते इति अस्माभिरुच्यते। तर्हि एकः एव कार्यकारणभावः भवति, तस्य तस्य पदार्थस्य तत्र तत्र अन्वयः उच्यते चेत् बहुलं कार्यकारणभावाः भवन्ति इति भवतां मते दोषः इति। तत्र वदति कार्य अनुभवानुरोधेन कार्यकारणभावः भवति, अनुभवानुरोधेन कार्यकारणभावः भवति। तत्र यथा अनुभवम् अस्माभिः कार्यकारणभावः वक्तव्यः। एवञ्च कार्यकारणभावः अधिकः भवति इति कृत्वा अनुभवस्य त्यागः अस्माभिः कर्तुं न शक्यते। तत्र एकम् उदाहरणं वदामि। अस्मिन् ग्रामे 1000 घटाः सन्ति इति मन्यता। तत्र 1000 घटाः सन्ति इति स्वीक्रियते चेत् गौरवं भवति, बुद्धिगौरवं भवति। अत्र ग्रामे एक एव घटः अस्ति इति उच्यताम् लाघवात् इति चेत् अनुभवविरोधे लाघवं किमपि न कुर्यात्। न हि दृष्टे अनुपपन्नं नाम, न हि दृष्टे अनुपपन्नं नाम इति प्रसिद्धो न्यायः। इदं नैयायिकैरेव नोच्यते। लघुमञ्जूषायां तिङर्थनिरूपणे नागेशभट्टाः अपि वदन्ति तत्तद्व्युत्पत्त्यनुसारेण तथा तथा बोधस्य तेषां तेषां जायमानत्वेन तथा तथा कार्यकारणभावानां सर्वेषाम् आवश्यकत्वेन तल्लाघव गौरव विचारस्य अयुक्तत्वात्। इदं तु तिङर्थनिरूपणे आचार्यस्य नागेशभट्टस्य वाक्यम्। अतः कार्यकारणभावानां तथा तथा सर्वेषाम् आवश्यकत्वेन इति तत्र कथितं वर्तते। इतः परं तत्र मीमांसकैः कश्चन प्रश्नः कृतः। चैत्रः कीदृशः इति प्रश्नः। चैत्रः कीदृशः इति प्रश्नः। वयं किम् उत्तरं वदामः? चैत्रः पाचकः इति उत्तरं वदामः। पचति इत्यत्र आख्यातार्थः एव विशेष्यः, भावना विशेष्यभूत। पचति इत्यत्र पाकानुकूलकृतिमान् चैत्रः पचति इत्यत्र पाकानुकूलकृतिमान् चैत्रः इति बोधः यदि नैयायिकैष्टः तर्हि कीदृशश्चैत्रः इति प्रश्ने चैत्रः पचति इति उत्तरं भवितुमर्हति। कीदृशः चैत्रः इति प्रश्ने चैत्रः पचति इति उत्तरं स्यात्। कीदृशश्चैत्र इति प्रश्नस्य यतः पाकानुकूलकृतिमान् चैत्रः इति उत्तरं समीचीनं किल इति मीमांसकैः पृष्टं। तत्र नैयायिकैः उच्यते पश्यतु कीदृशः चैत्रः इति प्रश्नवाक्यं। तत्र चैत्रः चैत्रविशेष्यकः बोधः जायते। अस्मात् प्रश्नवाक्यात् ज्ञानं जायते किल। तत्र चैत्रो विशेष्यः। कीदृशः इत्यस्य कोऽर्थः? जिज्ञासित धर्मावच्छिन्नः अर्थः। कश्चन धर्मः जिज्ञासितः तद्धर्म विशिष्टः इत्यर्थः। तद्धर्म विशिष्टः अभेद संबंधेन चैत्रे भासते। नीलो घटः इतिवत्। उत्तरवाक्यं किं भवति? चैत्रः पाचकः इति उच्यते चेत् पाचकत्वं जिज्ञासित धर्मः, पाचकत्व विशिष्टम् अभेद संबंधेन चैत्रे
बोध्यते चेत् इदम् उत्तरं भवति। चैत्रः पचति इति उत्तरं वक्तुं न शक्यते। पचति इत्युक्तौ तिङर्थः भावना, सा भावना आश्रयता संबंधेन चैत्रे भासते। प्रश्नकाले अभेद संबंधेन विशेषणं विशेष्ये शाब्दबोधे भासते। समाधानकाले शाब्दबोधे अन्य संबंधः भासते चेत् तत् उत्तरं न भवति। अत एव पाचकः इति उत्तरं समीचीनं, पचति इति उत्तरं न समीचीनम् इति अस्माभिरपि वक्तुं शक्यते इति नैयायिकाः ब्रुवन्ति। जिज्ञासित पदार्थस्य संसर्गो येन गम्यते तद् उत्तरमिति प्रोक्तम्, अन्यत् आभास संज्ञितम् इति पदवाक्यरत्नाकरः वदति। अनन्तरं पश्य मृगो धावति इति वर्तते किल, तत्र कथं बोधः वक्तव्यः इति चेत् यतैः उच्यते अयं महान् विचारः। एवं समाधानमात्रम् अहं वदामि। पश्य मृगो धावति, मृगपदार्थः धावन कृतौ अन्वेति व्युत्पत्ति वैचित्र्येण मृगनिष्ठा धावन कृतिः इति बोधः। तस्याः कृतेः कर्मतया दर्शनक्रियायाम् अन्वयः। नाम मृगकर्तृक मृगनिष्ठ धावनकृति कर्मक दर्शनं दर्शनकृतिः इति पर्यन्तं। दर्शनकृतिः इति न भवति, दर्शनाश्रयत्वं दर्शनम् इति भवतु। मृगकर्तृक धावनकर्मक दर्शनम् इति बोधः भवितुम् अर्हति। तत्र कृतेः कथं दर्शनं, कृतेः दर्शनं कथम् इति चेत्, कृतेः दर्शनं कथं चेत् सविशेषणे हि विधिनिषेधौ सति विशेष्ये बाधे विशेषणम् उपसंक्रामतः शिखी ध्वस्तः इति उच्यते। शिखा विशिष्टस्य ध्वंसः उच्यते। पुरुषस्तु अस्ति किल, तर्हि शिखायाः ध्वंसः इत्युच्यते। अत्रापि धावनकृतेः दर्शनं नास्ति चेदपि धावनस्य दर्शनं भवति इति। तत्र प्रश्नः, मृगोद्धावति इत्यत्र मृगस्य किल विशेष्यत्वं वक्तव्यं, प्रथमान्तर्थस्य किल विशेष्यत्वं वक्तव्यं। भाष्येण एकवाक्यता उक्ता इति कृत्वा भवता एतादृश बोधः किमर्थम् उच्यते? मृगकर्तृक धावनकृति कर्मक दर्शनम् इति बोधः किमर्थम् उच्यते? इदानीं प्रथमान्तार्थ मुख्य विशेष्यकत्वं त्यक्तं किल इति चेत् तत्र वदन्ति नैयायिकाः, अत एव यत्र समान विभक्तिकं विशेष्यवाचकं निपातपदं वा नास्ति तत्र प्रथमान्तार्थस्य विशेष्यभासक सामग्री अभावात् असौ मुख्य विशेष्यतया भासते इति प्रथमा विभक्ति निरूपणे सह व्युत्पत्तिवादे गदाधर भट्टाचार्यः उपपादयति। समान विभक्तिकं पश्यतु, चैत्रः इत्यस्ति, समान विभक्तिकं विशेष्यवाचक पदं नास्ति, निपात पदमपि नास्ति। चैत्रो न इति अस्ति चेत् न इति निपात पदं भवति, तदपि नास्ति। तत्र प्रथमान्तार्थस्य चैत्र इति अस्ति किल, तस्य विशेष्य भासक सामग्री नास्ति, सः अर्थः अन्यत्र विशेष्यतया भासितुं न शक्नोति।
अतः चैत्र इति तु मुख्यविशेष्यतया भासते। न केवलं तत् सुन्दरः इत्युक्तं, तत्रापि सुन्दरः इत्येव मुख्यविशेष्यतया भासते इति। एवञ्च सर्वत्र मुख्यविशेष्यतया प्रथमान्तार्थः भासते इति अस्माकं निर्बन्धः नास्ति। सत्यसम्भवे प्रथमान्तार्थः मुख्यविशेष्यतया भाति इति एते निरूपयन्ति। तत्र पश्यमृगो धावति इति विषये कश्चन विचारः अस्माभिः बहुकालात् पूर्वं कृतः। तदानीन्तन राष्ट्रीय संस्कृत संस्थानस्य पत्रिकायां सः लेखः आगतः वर्तते। ये इच्छन्ति ते पठितुं शक्नुवन्ति। कस्मिन् वर्षे इत्यपि अहं न स्मरामि, 93, 94, 95 तद् कदाचित् स्यात्। इतः परं अत्र केचन अंशाः उच्यन्ते। क्रियाविशेषणानां तत्र इदानीं शाब्दबोधे मुख्यविशेष्यः कः इति विषये मतत्रयं मया उक्तं। न्यायमते तु किञ्चित् अधिकतया उक्तं। तत्रैव हेतवः बहवः लभ्यन्ते इति कृत्वा तावदेव। अत्र क्रियाविशेषणानां कर्मत्वम् इत्यनुशासनादिति व्युत्पत्तिवादे एकं वाक्यमस्ति। तथा अनुशासनं तु नास्ति किल इति वैयाकरणाः पृच्छन्ति। इदं तु सीरदेवस्य वाक्यम्। इदं सीरदेवः स्तोकं पचति इत्यत्र सीरदेवः इति कश्चन महान् वैयाकरणः तस्य वाक्यं। तथैव यूपायदारु इत्यत्र तादर्थ्ये इति सूत्रान्तरेण चतुर्थी भवति इति गदाधर भट्टाचार्येण उक्तमस्ति। तत्र तादर्थ्ये चतुर्थी इति न सूत्रं, तत् वार्तिकं परन्तु तादर्थ्ये चतुर्थी इति सूत्रान्तरेण तादर्थ्यार्थे सूत्रान्तरेण इति लिखितं। तत् कथं सङ्गतम् इति चेत् तत्र पाणिनिसूत्रं नास्ति, गदाधर भट्टाचार्येण उपात्तं। तत् शर्ववर्मसूत्रम् इति पाणिनिवत् अन्येपि सूत्रकाराः आसन् इति तत्र उच्यते। केचन अंशाः मया उच्यन्ते। तद्वत् स्तोकं पचति इत्यत्र क्रियाविशेषणानां कर्मत्वम् इति सीरदेव वाक्येन निर्वाहः कृतः। तत्र गदाधर भट्टाचार्येण। परन्तु खण्डदेवाचार्यैः ततोऽन्यत्रापि दृश्यते इति प्रसिद्धं किञ्चित् पद्यं वर्तते। उपसर्वतसोः कार्या धिकुपर्यादिषु त्रिषु द्वितीयां रेडितान्तेषु ततोऽन्यत्रापि दृश्यते इति कात्यायन वाक्यमाश्रित्य स्तोकं पचति इत्यत्र द्वितीया विधानं संगच्छते इति वदन्ति खण्डदेवाचार्यः। एवं एतादृश विषयेषु तत्र आचार्याणां निर्णयाः अस्माभिः सावधानं द्रष्टव्याः। अस्मिन् दिने मया यद् उक्तमस्ति शाब्दबोधे मुख्यविशेष्यः कः इति यः तत्र विचारः, शाब्दबोधे मुख्यविशेष्यः कः इति योऽयं सिद्धान्तः मतत्रये वर्तमानः उक्तः अस्ति, तस्य विषये विवरणार्थम् अन्ये ग्रन्थाः भवद्भिः भूषणसारः, मञ्जूषा, खण्डदेवाचार्याणां ग्रन्थः भाट्टरहस्यं, व्युत्पत्तिवादः, व्युत्पत्तिवादस्य व्याख्यानं गूढार्थतत्त्वालोकः, तथा शाब्दतरङ्गिणी इति ग्रन्थः अस्माकं गुरुचरणैः रामानुजताताचार्यैः लिखितः।
महान् ग्रन्थः शाब्दबोधमीमांसा इति ग्रन्थः, एते ग्रन्थाः भवद्भिः द्रष्टव्याः भवन्ति। अयं शाब्दबोधः कश्चन सागरः, तत्र अस्माभिः दशसु दिनेषु यथाशक्ति सरलीकृत्य किञ्चित् उक्तमस्ति। तद् एतस्मिन् विषये भवद्भिः तत्र अविरतचिन्तनं कर्तव्यं। शाब्दबोधविषये चिन्तनं क्रियते चेत् लिंग्विस्टिक्स इति वदन्ति किल, मॉडर्न लिंग्विस्टिक्स इति वदन्ति, एन्शियंट लिंग्विस्टिक्स इति वदन्ति, तेषु विषयेषु भवतां महान् उपकारः भवति। अहं तावत् एतेन विरमामि। अत्र अयम् अस्मिन् वर्गे मम वाग्व्यापारः, शास्त्रीयः वाग्व्यापारः अयं भवति। अहम् एतदर्थं संस्कृतभारत्याः कृते सर्वथा मम कृतज्ञतां निवेदयामि। हरि ओम्। नमस्कारः। आचार्यः, अत्र कश्चन प्रश्नः। धातुना पुनः लकारेण च समानः अर्थः यदा कथ्यते तदा शब्दबोधस्य आकारः कथमिति? उदाहरणार्थं प्रेरयतु इत्यस्ति, विदधीत इत्यस्ति, वर्तते इत्यत्र, निमन्त्रयेत्, एतादृशेषु स्थलेषु धातुना पुनः इदानीं प्रेरणार्थे तत्र धातुरपि तादृशः, पुनः लोट् अपि प्रेरणार्थे तत्र अस्ति। एतादृशस्थलेषु शब्दबोधस्य आकारः पुनः द्वाभ्याम् उपात्तयोः अर्थयोः परस्परं कथं सङ्गतिः इति? भवद्भिः बहूनि उदाहरणानि दत्तानि किल, मया एकम् उदाहरणं वदामि, सुलभम् उदाहरणं सर्वेषां कृते। तत्र यो न्यायः स न्यायः सर्वत्र भवति। करोति इत्यस्ति किल, करोति, किञ्चित् शृण्वन्तु। करोति इत्यस्ति, कृञ् धातोः डुकुञ् करणे धातुः, धातुपाठः, कृञ् धातोः प्रयत्नः अर्थः इति नैयायिकाः वदन्ति, मीमांसकाः अपि वदन्ति, वैयाकरणं नेच्छेयुः, परन्तु प्रयत्नः अर्थः। ति इत्यस्ति किल, ति इत्यस्ति किल, ति इत्यस्यापि प्रयत्नः एव अर्थः। तत्र का गतिः इति चेत् ति इत्यस्य निरर्थकत्वम् इति रघुनाथशिरोमणिः वदति। रघुनाथशिरोमणिः क्षन्तव्यं, गङ्गेशोपाध्यायः वदति। परन्तु रघुनाथशिरोमणिः तादृशस्थले केवलम् आश्रयत्वम् अर्थः इति वदति। द्विवारं कृतिः न बोध्यते किल, द्विवारं कृतिः बोधयितुं न शक्यते इति कृत्वा धातुनैव यत्र सः अर्थः बोधितः तत्र तु तदुत्तर तिङः लकारस्य तदर्थकत्वं न स्वीक्रियते। अत्र तु वैयाकरणानां सम्मतिः न स्यात्, अहं जानामि। पाकः इत्यत्र सिद्धक्रिया बोध्यते, पचति इत्यत्र साध्यक्रिया भासते इति वदन्ति। तेषां रीत्या तु अन्या गतिः वक्तव्या वर्तते। मीमांसकमतेपि केषुचित् स्थलेषु अन्या रीतिः वर्तते। अनन्तरं वदामि, सुलभतया एवं वक्तुं शक्यते। धातुनैव यत्र लकारस्य अर्थः बोधितः भवति तत्र लकारार्थः केवलम् आश्रयत्वमेव अथवा निरर्थकत्वं लकारस्य। वदन्तु, अन्ये पृच्छन्तु। प्रणमामि आचार्याः। अत्र भावना मुख्य विशेष्य अत्र भावप्रधानमाख्यातम् अयं सिद्धान्तः न्यायशास्त्रानुरोधेनापि सम्यक् भवति इति अत्र भवद्भिः उक्तं। कृतिः अङ्गीक्रियते नैयायिकैः तिङर्थः, स भावना एव। कृति भावना अनयोः साम्यं वर्तते वा? साम्यम् अस्ति। भावना वचनस्थः, तत्र भावना नाम कृतिः इति। भावना अत्र एतस्मिन् विषये विचारः कुत्र अस्ति, भावार्थाधिकरणम् इति मीमांसायां वर्तते। तत्र खण्डरेवाचार्येण महान् विचारः कृतः। तत्र भावना नाम कृतिरेव इति। पार्थसारथिमिश्राः भावना नाम व्यापारः इति वदति, मिश्राः वदन्ति, परन्तु खण्डदेवाचार्येण कृतिः इत्येव उक्तमस्ति।
भावना नाम कृतिः परन्तु वैयाकरणास्तु भावो भावना नाम तैव धातु उत्पादनाय व्यापारो अन्यविधं भावना अस्ति किल ते तथा वदन्ति तत्र वस्तु विषयकः भूधातुः भवति तदुपरि प्रत्ययः सः प्रत्ययः यदि कस्मिंश्चित् अर्थे भवति तदानीम् एकः अर्थः भवति स्वार्थे भवति चेत् अर्थः न भवति भावः इत्यस्ति किल भावः इत्यस्य भावना इत्यर्थोऽपि तथैव भवति भाव्यते घञ् प्रत्ययः अकर्तरिचकारके संज्ञायाम् इत्यस्ति अकर्तरिचकारके संज्ञायाम् इति घञ् प्रत्ययः भवति तद् भावना इत्यर्थेपि भावशब्दस्य अन्वयः कर्तुं शक्यते केवलं भावः इत्यर्थेपि कर्तुं शक्यते पूर्वं भवद्भिः सत्यमेव उक्तं यत्र तिङर्थस्य कृतौ बाधः भवति तदा तिङर्थः आश्रयत्वम् अङ्गीक्रियते एव ज्ञानार्थधातु समव्यवहारे व्युत्पत्तिवादे सर्वत्र आश्रयत्वम् एव अङ्गीकृतम् एवं सम्यक् मम तु किं भवति यद्यपि मया शाब्दबोधविषये परिचयः कश्चन कृत एव परन्तु मम न्यायशास्त्ररीत्या व्युत्पत्तिवादे यावान् परिचयः मम अस्ति अधिकः परिचयः अस्ति अतः न्यायशास्त्ररीत्या एव निगमनं करोमि अतः अन्यानि शास्त्राणि तत्र दोषयुक्तः इति अर्थः नास्ति अस्माभिः तत्र लेशोऽपि न ज्ञातः वर्तते अतः सर्वाणि शास्त्राणि पुनः पुनः अध्येतव्यानि इति प्रणामाः। अस्तु क्रियाविशेषणानां क्लीबत्वं कर्मत्वम् इत्ययं न्यायः वर्तते। एवं न्यायः यदि सार्वत्रिकः स्यात् तर्हि वेगेन धावति इत्यत्र कथं समाधानं वक्तव्यम् इयम् अस्माकं वेगेन धावति इति वा नहीं क्रियाविशेषणानां कर्मत्वं वेगेन इत्यत्र वेगशब्दः क्रियाविशेषणं वा वेगेन धावति इत्युक्तौ तत्र वेगाभिन्न धावनं नास्ति किल धावनं वेगरूपं वा धावनं वेगयुक्तं भवति धावनं वेगयुक्तं भवति वेगजन्यं भवति यद्वा भवतु वेगरूपं धावनं नास्ति किल स्तोकं पचति इत्यत्र स्वल्पं पचति इत्यर्थः मधुरं गायति इत्यत्र मधुराभिन्नं गानम् इत्यर्थः वेगस्य तथा नास्ति किल तथा नास्ति अस्तु अन्यः कोऽपि अस्ति वा प्रणामः आचार्यः एष नवीनभट्टः नवीनभट्टः आम् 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 प्रकृतिप्रत्ययौ सहार्थं ब्रूतः तयोः प्रत्ययार्थस्य प्राधान्यम् इति मीमांसकाः भवन्तः मुखं प्रदर्शयतु भवन्तः दृष्टवान् इति भाति मम मुखदर्शनेन किं भवति भवन्मुखं द्रष्टव्यमस्ति मया युवानः भवतां मुखदर्शने आनन्दः भवति अहं तु वृद्धः अस्तु तत्र प्रकृतिप्रत्ययौ मीमांसकानां तादृशः आग्रहः कुतः इति इदं तु प्राचीन अनुशासनमिदं प्रकृतिप्रत्ययौ प्रत्ययार्थं संभूतः तयोस्तु प्रत्ययः प्राधान्येन इति आग्रहः नास्ति अनुशासनं भो इदम् अनुशासनं तु अनुवर्तनीयं किल सत्यं सत्यं अस्तु शृङ्गेरितः भवान् भाषते न श्रूयते भोः श्रवणे मम क्लेशः अस्ति चर्चा न श्रूयते न श्रूयते भवतां नाम शेषमणि शुक्ला न श्रूयते क्षन्तव्यं न श्रूयते केवल बाधा वर्तते भवतां पक्षतः इति मन्ये अस्तु आचार्यः श्वस्तनदृष्ट्या एकक्षणं
श्वः सर्वैः ज्ञातमेव श्वः साक्षात् 6:00 अत्र समारोपकार्यक्रमः भविष्यति। समारोपकार्यक्रमे आचार्याः विश्वनाथगोपालकृष्णशास्त्रिणः ते महामहोपाध्यायाः राजमहेन्द्रवरतः ते उपस्थिताः भविष्यन्ति। अनन्तरं युवपण्डितयोः वाक्यार्थः अपि आदर्शवाक्यार्थः अपि भविष्यति। श्वः अस्य सत्रस्य शब्दबोधसत्रस्य समारोपकार्यक्रमः। तत्र कञ्चित् कालं यावत् अनुभवकथनाय अपि अवसरः भविष्यति। अतः योग्याः गुणांशाः अनुभवाः तत्र पुरस्करिष्यन्ते। अतः तदपि भवद्भिः वक्तव्यं। सर्वेपि उपस्थास्यामहे इति निवेदनमस्ति। धन्यवादः भोः। वयं गच्छामः वा? नमस्काराः, प्रणामाः। एवम् आचार्याः, नमो प्रणामाः।